वासुदेव भगवान की जय। प्यारे कृष्ण कन्हैया लाल की जय। श्रीमद् भागवत पंचम स्कंध चल रहा है, अध्याय 19। श्री शुक उवाच। किं पुरुषे वर्षे भगवन्तम् आदिपुरुषम् लक्ष्मणाग्रजं सीताभिरामं रामं तच्चरणसन्निकर्षाभिरतः परं भागवतो हनुमान् सह किं पुरुषैर्विरतभक्तिरुपास्ते। आर्ष्टिशेणेन सह गन्धर्वैरनुगीयमानां परं कल्याणीं भर्तृभगवत्कथां समुपशृणोति स्वयं चेदं गायति। ॐ नमो भगवते उस्तम श्लोकाय नमः। आर्यलक्षणशीलव्रताय नमः। उपशिक्षितात्मन उपासितलोकाय नमः। साधुवादनिकषणाय नमो ब्रह्मण्यदेवाय महापुरुषाय महाराजाय नमः इति। यत्तद्विशुद्धानुभवमात्रमेकं स्वतेजसा ध्वस्तगुणव्यवस्थं प्रत्यक्प्रशान्तं सुधियोपलम्भनं यनामरूपं निरहं प्रपद्ये। मर्त्यावतारस्त्विमर्त्यशिक्षणं रक्षोवधायैव न केवलं विभोः। कुतोऽन्यथा स्याद्रमतः स्व आत्मनः सीताकृतानि व्यसनानीश्वरस्य। न वै स आत्मात्मवतां सुहृत्तमः सक्तस्त्रिलोक्यां भगवान् वासुदेवः। न स्त्रीकृतं कस्मलमश्नुवीत न लक्ष्मणं चापि विहातुमर्हति। न जन्मनूनं महतो न सौभगं न वाङ् न बुद्धिर्नाकृतिस्तोषहेतुः। तैर्यद्विशिष्टानपि नो वनौकसच्चकार सख्ये बत लक्ष्मणाग्रजः। सुरोऽसुरो वाप्यथवा नरो नरः सर्वात्मना यः सुकृतज्ञमुत्तमं भजेत रामं मनुजाकृतिं हरिं य उत्तरानन्यत्कौसलान्दिवमिति। भारतेऽपि भगवान् नारायणाख्य आकल्पान्तमुपचितधर्मज्ञान वैराग्यैश्वर्यसमो परमात्मोपलम्भन् मनुग्रहायात्मतानुकम्पया तपोव्यक्तगतिश्चरति। तं भगवान् नारदो वर्णाश्रमवतिभिर्भारतीभिः प्रजाभिर्भगवत्प्रोक्ताभ्यां साङ्ख्ययोगाभ्यां भगवदनुभावोपवर्णनं सावर्णैरुपदेक्ष्यमाणः परं भक्तिभावेनोपसरति इदं चाभिगृह्णाति। ॐ नमो भगवते उपशमशीलायोपरतानात्म्याय नमो किञ्चनवित्ताय ऋषिऋषभाय नरनारायणाय परमहंस परम गुरुवे आत्मा रामाधिपतये नमो नमः इति। गायति चेदं कर्तास्य सर्गादिषु यो न बध्यते न हन्यते। देहगतोऽपि दैहिकैः द्रष्टुर्न द्रव्यस्य गुणैर्विदुष्यते। तस्मै नमो सत्यविविक्तसाक्षिणे। इदं हि योगेश्वर योगे नैपुणं हिरण्यगर्भो भगवान् जगाद यदन्तकाले त्वयि निर्गुणे मनो भक्त्या दधितोज्झितदुष्कलेवरः। यथैहिमा
यथैहि कामलम्पटः सुतेषु दारेषु धनेषु चिन्तयन् संकेतविद्वान् कुकलेवरात्ये याद्यस्तस्य यत्नः श्रम एव केवलम् तन्नः प्रभो त्वं कुकलेवरार्पितां त्वन्माययाहं मतामधोक्षज भिन्द्यामयेनाशु वयं सुदुर्भिदां विधेहि योगं त्वयि न स्वभावमिति भारतेऽप्यस्मिन् वर्षे सरिच्छैलाः सन्ति बहवो मलयो मङ्गलप्रस्थो मैनाकस्त्रिकूट ऋषभः कूटकः कोल्लकः सह्यो देवगिरिऋष्यमूकः श्रीशैलो वेङ्कटो महेन्द्रो वारिधारो विन्ध्यः शुक्तिमान् नृक्षगिरिः पारियात्रो द्रोणश्चित्रकूटो गोवर्धनो रैवतकः ककुभो नीलो गोकामुख इन्द्रकीलः कामगिरिरिति चान्ये च शतसहस्रशः शैलास्तेषां नितम्बप्रभवा नदा नद्यश्च सन्त्यसङ्ख्याताः एतासामुपो भारत्यः प्रजानामभिरेव पुनन्ति नामात्मना चोपस्पृशन्ति चन्द्रवसा ताम्रपर्णी औटोदाकृतमाला वैहायसी कावेरी वेणी पयस्विनी शर्करावर्ता तुङ्गभद्रा कृष्णा वेण्या भीमरथी गोदावरी निर्विन्ध्या पयोष्णी तापी रेवा सुरसा नर्मदा चर्मण्वती सिन्धुरन्ध्रः षोडश्च नदौ महानदी वेद स्मृतिर्ऋषिकुल्या त्रिशामा कौशिकी मंदाकिनी यमुना सरस्वती द्रषद्वती गोमती सरयू रोधस्वती सप्तवती सुषोमा शशद्रु चंद्रभागा मरुद्वृधा वितस्ता अशिक्नी विश्वेति महानद्यः अस्मिन्नेव वर्षे पुरुषैर्लब्धजन्मभिः शुक्ललोहितकृष्णवर्णेन स्वारब्धेन कर्मणा दिव्यमानुषनारकगतयो बह्व्य आत्मन आनुपूर्वेण सर्वा ह्येव सर्वेषां विधीयन्ते यथा वर्णविधानम् अपवर्गश्चापि भवति यो असौ भगवति सर्वभूतात्मन्यात्मे निरुक्ते अनिलयने परमात्मनि वासुदेवे अनन्यनिमित्तभक्तियोगलक्षणो नानागतिनिमित्ता विद्याग्रन्थिरन्धन द्वारेण यदा हि महापुरुषप्रसङ्गः एतदेव हि देवा गायन्ति अहो अमीषां किं कार्यशोभनं प्रसन्न येषां स्विदुत् स्वयं हरिः यैर्जन्म लब्धं नृषुभारताजिरे मुकुन्द सेवौपैकं स्पृहाहिनः किं दुष्करैर्नः क्रतुभिस्तपोव्रतैर्दानादिभिर्वा द्विजेन फल्गुना न यत्र नारायण पादपङ्कज स्मृतिः प्रमुष्टास्तीन्द्रियोत्सवात् कल्पायुषां स्थानजयात् पुनर्भवात् क्षणायुषां भारतभुजयो वरं क्षणेन मर्त्येन कृतं मनस्विनः सन्न्यस्य संयान्त्य अभयं पदं हरे न यत्र वैकुण्ठकथासुधापगा न साधवो भागवतास्तदाश्रयः न यत्र यज्ञेशमुखा महोत्सवः सुरेशलोकोऽपि न वै ससेव्यतां प्राप्ता नृजातिं तुह्ये च जन्तवो
ज्ञानक्रियाद्रव्यकलापसंभ्रतां न वै यतेरन्पुनर्भवायते भूयो बनौका इव यान्ति बन्धनं यैः श्रद्धया बर्हिषि भागसो हविर्निरुक्तमिष्टं विधिमन्त्रवस्तुतः एकः प्रथङ्गनाभिराहुतो मुदा गृह्णाति पूर्णः स्वयमाशिषां प्रभुः सत्यं दिशत्यर्थित्वमर्थितो नृणां नैवार्थदो यत् पुनरर्थिता यथा स्वयं विधत्ते भजतामनिच्छतामिच्छाभिधानं निजपादपल्लवम् यद्यत्र नः स्वर्गसुखावशेषितं सृष्टस्य सूक्तस्य कृतस्य शोभनं तेनाजनाभे स्मृतिमज्जन्म नः स्याद्वर्षे हरिर्यद्भजतां शमतनोति। श्रीशुक उवाच जम्बूद्वीपस्य च राजन् उपद्वीपानष्टौ ह्येक उपदिशन्ति सागरात्मजरैश्वान्वेषण इमां महीं परितो निखद्भिरुपकल्पितान् तद्यथा स्वर्णप्रस्थश्चन्द्र शुक्ल आवर्तनो रमणको मन्दरहरिणः पाञ्चजन्यः सिंहलोलङ्केति एवं तौ भारतोत्तम जम्बूद्वीपवर्षविभागो यथोपदेशम् उपवर्णित इति श्रीमद्भागवते महापुराणे पारमहंस्यां संहितायां पंचमे स्कन्धे जम्बूद्वीपवर्णनं नाम एकोनविंशोऽध्यायः। बोलो वृंदावन बिहारी लाल की जय। अथ विंशोऽध्यायः। श्रीशुक उवाच अतः परं प्लक्षादीनां प्रमाणलक्षणसंस्थानतो वर्षविभाग उपवर्ण्यते जम्बूद्वीपो अयं यावत् प्रमाणविस्तारस्तावता क्षारोदधिना परिवेष्टितो यथा मेरुर्जम्बाख्येन लवणो दधिरपि ततो द्विगुणविशालेन प्लक्षाख्येन परिक्षिप्तो यथा परिखा बाह्योपवनेन प्लक्षो जम्बूप्रमाणो द्वीपाख्याकरो हिरण्मय उत्थितो यत्राग्निरूपास्ते सप्तजिह्वस्तस्याधिपतिः प्रियव्रतात्मज इदमजिह्वः स्वं दीपं सप्तवर्षाणि विभज्य सप्तवर्षनामभ्य आत्मजेभ्यः आकलय्य स्वयमात्मयोगेनोपरराम् शिवं यवशं सुभद्रं शान्तं क्षेमं रतं भयमिति वर्षाणि तेषु गिरयो नद्यश्च सप्तैवाभिज्ञाताः मणिकूटो वज्रकूट इन्द्रसेनो ज्योतिष्मान् सुपर्णो हिरण्यष्ठिवो मेघमाल इति सेतुशैलाः अरुणा नम्राङ्गिरिषि सावित्री सुप्रभाता ऋतंभरा सत्यंभरा इति महानद्याः यासां जलोपस्पर्शन् विधूतरजस्तमसो हंसपतङ्गोर्ध्वायन् सत्याङ्गसंज्ञाश्चत्वारो वर्णाः सहस्रायुषो विविधोपम संदर्शन प्रजननाः स्वर्गद्वारं त्रय्या विद्यया भगवन्तं त्रयीमयं सूर्यमात्मानं यजन्ते प्रत्नस्य विष्णुरूपं यत् सत्यस्य तस्य ब्रह्मणः अमृतस्य च मृत्योश्च सूर्यमात्मानमीमहीत् प्लक्षादिषु पञ्चसु पुरुषाणाम् आयुरिन्द्रियमोजः सहोबलं बुद्धिर्विक्रम इति च सर्वेषामौत्पत्तिकी सिद्धिर्विशेषेण वर्तते प्लक्षः स्वसमानेनेक्षुरसोदेनावृतो यथा तथा द्वीपोऽपि शाल्मलो द्विगुणविशालः समानेन सुरोदेनावृतः परिवृङ्क्ते यत्र हा वै शाल्मली प्लक्षायामा यस्यां वाव किल निलयमाहुर्भगवतश्छन्दः स्तुतः पतत्रिराजस्य सा द्वीपहूतये उपलक्ष्यते तद्द्वीपाधिपतिः
प्रियव्रतात्मजो यज्ञबाहुः स्वसुतेभ्यः सप्तभ्यस्तन्नामानि सप्तवर्षाणि व्यभजत् सुरोचनं सौमनस्य रमणकं देववर्षं पारिभद्रम् आप्यायनम् अविज्ञातमिति। तेषु वर्षाद्रयो नद्यश्च सप्तैवाभिज्ञाताः स्वरसः शतशृङ्गो वामदेवः कुन्दो मुकुन्दः पुष्पवर्षः सहस्रश्रुतिरिति अनुमतिः सिनीबाली सरस्वती कुः रजनी नन्दा राकेति। तद्वर्षपुरुषाः श्रुतधर वीर्यधर वसुन्धरेशन्धर संज्ञा भगवन्तं वेदमयं सोमम् आत्मानं वेदेन यजन्ते स्वगोभिः पितृदेवेभ्यो विभजन् कृष्णशुक्लयोः प्रजानां सर्वासां राजान्धः सोमो न आस्त्विति। एवं सुरोदाद्बहिस्तद्विगुणः समानेनाव्रतो घृतोदेन यथा पूर्वं कुशद्वीपो यस्मिन् कुशस्तम्भो देवकृतस्तद्विपाख्याकरो ज्वलन इवापरः स्वशस्परोचिषा दिशो विराजयति। तद्दीपपतिः प्रेयव्रतो राजन् हिरण्यरेतानां स्वं दीपं सप्तभ्यः स्वपुत्रेभ्यो यथाभागं विभज्य स्वयं तप आतिष्ठत्। वसुवसुदानदृढरुचिः नाभिगुप्तस्तुत्यव्रतविविक्तवामदेवानां नामभ्यः। तेषां वर्गेषु सीमागिरयो नद्यश्चाभिज्ञाताः सप्तैव चक्रश्चतुःशृङ्ग कपिलश्चित्रकूटो देवानीक ऊर्ध्वरोमा द्रविण इति रसकुल्या मधुकुल्या मित्रविन्दा श्रुतविन्दा देवगर्भा घृतच्युता मन्त्रमालेति। यासां पयोभिः कुशदीपौकसः कुशलकोविदाभियुक्तकुलकसंज्ञा भगवन्तं जातवेदस्वरूपिणं कर्मकौशलेन यजन्ते। परस्य ब्रह्मणः साक्षात् जातवेदोषि हव्यवाटदेवानां पुरुषाङ्गानां यज्ञेन पुरुषं यजेति। तथा घृतोद्बहिः क्रौञ्चद्वीपो द्विगुणः स्वमानेन क्षीरोदेन परित उपक्लृप्तो व्रतो यथा कुशद्वीपो घृतोदेन यस्मिन् क्रौञ्चौ नाम पर्वतराजो द्वीपनामनिर्वर्तक आस्ते। यो असौ गुहप्रहरणोन्मथितनितम्बकुञ्जोऽपि क्षीरोदेनासिञ्च्यमानो भगवता वरुणेनाभिगुप्तो विभयो बभूव। तस्मिन्नपि प्रेयव्रतो घृतपृष्ठो नामाधिपतिः स्वे द्वीपे वर्षाणि सप्त विभज्यतेषु पुत्रनामसु सप्त रिक्तादानवर्षपान्निवेश्य स्वयं भगवान् भगवतः परम कल्याण यशस् आत्मभूतस्य हरेश्चरणारविन्दम् उपजगाम। आमो मधुरुहो मेघपृष्ठः सुधामा भ्राजिष्ठो लोहितार्णो वनस्पतिरिति घृतपृष्ठसुतास्तेषां वर्षगिरयः सप्तैव नद्यश्चाभिख्याताः शुक्लो वर्धमानो भोजन उपबर्हिणो नन्दो नन्दनः सर्वतो भद्र इति अभया अमृतौघा आर्यका तीर्थवती रूपवती पवित्रवती शुक्लेति। यासामम्भः पवित्रम् अमलम् उपयुञ्जानाः पुरुषऋषभद्रविणदेवकसंज्ञा वर्षपुरुषा आपोमयं देवमपां पूर्णो नाञ्जलिना यजन्ते। आपः पुरुषवीर्या स्थः पुनन्तिर्भूर्भुवः सुवः तानः पुनीतामि भग्नीः स्पृशतामात्मना भुव इति। एवं पुरस्तात् क्षीरोदात् परित उपवेशितः शाकद्वीपो 32 समानेन च दधिमण्डोदेन परितो यस्मिन् शाको नाम महीरुहः स्वक्षेत्रव्यपदेशको यस्यः महाशुरभिगन्धस्तं द्वीपमनुवासयति। तस्यापि प्रेयव्रत एवाधिपतिर्नाम्ना मेधातिथिः सोऽपि विभज्य सप्तवर्षाणि पुत्रनामानि तेषु स्वात्मजान् पुरोजव मनोजव पवमान ध्रुमानीक चित्ररेफ बहुरूप विश्वाधार संज्ञानिधाप्याधिपतीन् स्वयं भगवत्यनन्त आवेशितमतिस्
तपोवनं प्रविवेश। एतेषां वर्षमर्यादा गिरयो नद्यश्च सप्त सप्तैव ईशान उरुशृङ्गो बलभद्रः शतकेसरः सहस्रोतो देवपालो महानस इति अनघायुर्दा उभयस्पृष्टिर्पराजिता पंचपदी सहस्रश्रुतिर्निजधृतिरिति। तद्वर्षपुरुषार्तव्रतसत्यव्रतदानव्रतानुव्रतनामानो भगवन्तं वायव्यात्मकं प्राणायां विधूतरजस्तमसः परं समाधिना युजन्ते। अन्तः प्रविश्य भूतानि यो बिभर्त्यात्मकेतुभिः अन्तर्यामीश्वरः साक्षात् पातु नो यद्वशे स्फुटम्। एवमेव दधिमण्डोदात् परतः पुष्करद्वीपस्ततो द्विगुणायामः समन्तत उपकल्पितः समानेन स्वादुदकेन समुद्रेण बहिरावृतो यस्मिन् बृहत्पुष्करं ज्वलनशिखामलकनकपत्रायुतायुतं भगवतः कमलासनस्याध्यासनं परिकल्पितम्। तद्दीपमध्ये मानसोत्तरनामैक एवार्वाचीन पराचीन वर्षयोर्मर्यादाचलोऽयुत योजनोच्छ्रायामो यत्र तु चतस्रषु दिक्षु चत्वारि पुराणि लोकपालनाम इन्द्रादीनां यदुपरिष्टात् सूर्यरथस्य मेरुं परिभ्रमतः संवत्सरात्मकं चक्रं देवानामहोरात्राभ्यां परिभ्रमति। तद्दीपस्याप्यधिपतिः प्रियव्रतो वीतिहोत्रो नामैस्तस्यात्मको रमणकधातकीनामानौ वर्षपति नियुज्य सा स्वयं पूर्वजवद भगवत्कर्मशील एवास्ते। तद्वर्षपुरुषा भगवन्तं ब्रह्मरूपिणं सकर्मकेण कर्मणाराधयन्तीदं चोदाहरन्ति। यत्तत्कर्ममयं लिङ्गं ब्रह्मलिङ्गं जनोर्चयेत् एकान्तम् अद्वयं शान्तं तस्मै भगवते नम इति। ततः परस्ताल्लोकालोकनामाचलो लोकालोकयोरन्तराले परित उपक्षिप्तः यावन्मानसोत्तरमेवोरन्तरं तावती भूमिः काञ्चनयनयादर्शत लोपमा यस्यां प्रहितः पदार्थो न कथञ्चिन् पुनः प्रत्युपलभ्यते तस्मात् सर्वसत्त्वपरिहृतासीत्। लोकालोक इति समाख्या यदनेनाचलेन लोकालोकस्यान्तर्वर्तिर्नावस्थाप्यते। सलोकत्रयान्ते परित ईश्वरेण विहितो यस्मात् सूर्यादीनां ध्रुवापवर्गाणां ज्योतिर्गणानां गभस्तयोरर्वाचीनास्त्रीन् लोकान् वितन्वा न कदाचित् पराचीना भवितुमुत्सहन्ते तावदुन्नहनायामः। एतावान्लोकविन्यासो मानलक्षणसंस्थाभिर्विचिन्तितः कविभिः स तु 50कोटिगणितस्य भूगोलस्य तुरीयभागोऽयं लोकालोकाचलः। तदुपरिष्टाच्चतस्रश्वासास्वात्मयोनिनाखिलज जगद्गुरुणाधिनिवेशिता ये द्विरदपतय ऋषभः पुष्करचूडो वामनो पराजित इति सकललोक स्थितिहेतवः। तेषां स्वविभूतीनां लोकपालानां च विविधवीर्योपब्रह्मणाय भगवान् परं महापुरुषो महाविभूतिपतिरन्तर्याम्यात्मनो विशुद्धसत्त्वं धर्मज्ञानवैराग्यैर ऐश्वर्याध्यष्टमहासिद्धयो सिद्ध्युपलक्षणं विश्वक्सेनादिभिः स्वपार्षदप्रवरैः परिवारितो निजबलायुधोपशोभितैर्निजभुजदण्डैः सन्धारयमाणस्तस्मिन् गिरिवरे समन्तात् सकललोकस्वास्ते। आकल्पमेवं वेशं गत एष भगवान् आत्मयोगमायया
विरचित विविध लोकयात्रा गोपीथा येत्यर्थः। योऽन्तर्विस्तार एतेन ह्यलोकपरिमाणं च व्याख्यातं यद् बहिर्लोकालोकाचलात् ततः परस्ताद्योगैश्वरगतिं विशुद्धामुदाहरन्ति। अण्डमध्यगतः सूर्योऽध्यावा भूम्योर्यदन्तरं सूर्याण्डगोलयोर्मध्ये कोट्यः स्युः पञ्चविंशतिः। मृतेण्डेश एतस्मिन् यद्भूत् ततो मार्तण्ड इति व्यपदेशः हिरण्यगर्भ इति। यद्धिरण्याण्डसमुद्भवः सूर्येण हि विभज्यन्ते दिशाखं द्यौर्मही भेदा स्वर्गापवर्गौ नरकारसौकांसि च सर्वशः। देवतिर्यं मनुष्याणां सरीसृपसविरुधां सर्वजीवनिकायानां सूर्य आत्मा दृगीश्वरः इति श्रीमद्भागवते महापुराणे पारमहंस्यां संहितायां पंचमस्कन्धे भुवनकोशवर्णने समुद्रवर्षसन्निवेशपरिमाणलक्षणो 20वाध्यायः। बोलो वृंदावन बिहारी लाल की जय। त्वदीयमस्तु गोविन्दं तुभ्यमेव समर्पयेत्।